नमाव्यादेभ्यो वीर्यद्भ्यश्च वो नमो नमः अग्नाभ्य संग्रहीतुभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमः रातेभ्यो रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महाभ्या क्षुल्लकेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानीभ्यश्च वो नमो शत्रुभ्यः संग्रहीतुभ्यश्च वो नमो नमः पक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुंजिष्टेभ्यो निषादेभ्यश्च वो नमो नमः यशुगुरुधन्वत्कृभ्यश्च वो नमो नमः भूयाभ्यः स्विनेभ्यश्च वो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः नमो सर्वाय नमः नमो नीलग्रीवाय श्रीगन्धाय नमः सहस्राक्षाय